ஸ்ரீபாதுகாசகஸ்ரம் புஷ்பபத்ததி தொடர்கிறது. ஸ்ரீமான் வெங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவர்யோ மே சந்நிதத்தாம் சதா ஹ்ருதி. दिशि दिशि मुनिपत्न्यः दिशि दिशि मुनिपत्न्यः दिशि दिशि मुनिपत्न्यः दण्डकारण्यभागे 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 न जहति बहुमानान् न जहति बहुमानान् न जहति बहुमानान् नूनमद्यापि मूलम् नूनमद्यापि मूलम् नूनमद्यापि मूलम् रघुपतिपदरक्षे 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 त्वत्परिष्कारहेतोः त्वत्परीक्षारहेतोः त्वत्परीक्षारहेतोः अपचितकुसुमानाम् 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 आश्रमानोकहानाम् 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 घटयसि परिपूर्णात् घटयसि परिपूर्णात् घटयसि परिपूर्णात् कृष्णमेघप्रचारे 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 कृतिभिः उपहृतैस्त्वं कृतिभिः उपहृतैस्त्वं कृतिभिः उपहृतैस्त्वं केतकीगर्भपत्रैः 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 रतनुपरिमाणात् भरतनुपरिमाणात् भरतनुपरिमाणात् वामतः श्यामलानाम् वामतः श्यामलानां वामतः श्यामलानां प्रणति समयलग्नान् प्रणति समयलग्नान् प्रणति समयलग्नान् पादुके मौलिचन्द्रान् पादुके मौलिचन्द्रान् पादुके मौलिचन्द्रान् परिचरणनियुक्तैः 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 पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः पवनतनयमुख्यैः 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 अर्पितां त्वत्समीपे अर्पितां त्वत्समीपे अर्पितां त्वत्समीपे विनतविधिमुखेभ्यः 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 निर्विशेषां द्विरेपाः निर्विशेषां द्विरेफाः निर्विशेषां द्विरेफाः कथमपि विभजन्ते कथमपि विभजन्ते कथमपि विभजन्ते काञ्चनीं पद्मपङ्क्तिं काञ्चनीं पद्मपङ्क्तिं काञ्चनीं पद्मपङ्क्तिं विधिशिवपुरुहूत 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 स्पर्शितैर्दिव्यपुष्पैः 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 त्वयि सह निपतन्तः त्वयि सह निपतन्तः त्वयि सह निपतन्तः तत्तदुद्यानभृङ्गाः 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 मधुरिपुपदरक्षे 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 मञ्जुभिः स्वैर्निधानैः मञ्जुभिः स्वैर्निदानैः
मञ्जुभिः स्वैर्निदानैः अविदितपरमार्थान् अविदितपरमार्थान् नूनमध्यापयन्ति नूनमध्यापयन्ति प्रशमयति जनानां संज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् अनुदिनम् उपयातैः उत्थितं दिव्यपुष्पैः निगमपरिमलं ते निर्विशन् गन्धवाहः अखिल भुवनरक्षा नाटिकां दर्शयिष्यन् अनिमिषतरुपुष्पैः अर्चिते रङ्गमध्ये अभिनयमनुरूपम् शिक्षयत्यात्मना त्वाम् प्रथमविहितलास्यः पादुके रङ्गनाथः अगलितनिजरागाम् देवि विष्णोः पदं तत् त्रिभुवनमहनीयाम् प्राप्य सन्ध्यामिव त्वाम् भवति विबुधमुख्यैः स्पष्टतारानुषङ्गाम् परिसरपतितैस्ते पारिजातप्रसूनैः व्यञ्जन्त्येते विभवमनघम् रञ्जयन्तः श्रुतीर्णः प्राध्वं रङ्गक्षितिपतिपदम् पादुके धारयन्त्याः नादैरन्तर्निहितनिगमैः नन्दनोद्यानभृङ्गाः
नन्दनोद्यानभृङ्गाः नन्दनोद्यानभृङ्गाः दिव्यैः पुष्पैः स्नपितवपुषः दिव्यैः पुष्पैः स्नपितवपुषः दिव्यैः पुष्पैः स्नपितवपुषः देवि सौस्नातिकास्ते देवि सौस्नातिकास्ते देवि सौस्नातिकास्ते किं पुष्पैः किं पुष्पैः किं पुष्पैः तुलसीदलैरपि कृतं तुलसीदलैरपि कृतं तुलसीदलैरपि कृतं दूर्वापि दूरे स्थिता दूर्वापि दूरे स्थिता दूर्वापि दूरे स्थिता त्वत्पूजासु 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 मुकुन्दपादुकृपया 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 त्वं कामधेनुः सदां त्वं कामधेनुः सतां त्वं कामधेनुः सतां प्रत्यग्राहृत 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 दर्भपल्लवलव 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 ग्रासापि लोषोन्मुखी ग्रासाभिलोषोन्मुखी ग्रासाभिलोषोन्मुखी धेनुस्तिष्ठतु सा धेनुस्तिष्ठतु सा धेनुस्तिष्ठतु सा वसिष्ठभवन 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 द्वारोपकण्ठस्थले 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 चूडारग्वधरजसा चूडारग्वदरजसा चूडारग्वदरजसा चूर्णस्नपनम् चूर्णस्नपनं चूर्णस्नपनं विधायते पूर्वम् विधायते पूर्वं विधायते पूर्वं रङ्गेशपादुके त्वाम् रङ्गेशपादुके त्वां रङ्गेशपादुके त्वाम् अभिषिञ्चति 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 मौळिगङ्गया चम्पुः मौळिगङ्गया शम्भुः मौळिगङ्गया शम्भुः पुष्पपद्धतिः मुत्रिट्टु कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।